ऊँ क्ली क्लेम गणपत नम वरद सर्वजनमे जमाय स्वाहा ओं ऐं श्री श्री नमः नम शिवशक्त रूप ओम नम शिवाय ओम ओं ओं श्री गुरभ्यो नम मच्ल वेणुगोपालदत्ताेय नम ओं नम शिवाय ओ भैरवाय नम ओम हस्तभरवाय नम ध्यान स्त्र भैरव पूर्ण कैरस परात्मन शर्कपरा मूढ़ास्ते न जानते मोहिता शिव मयया भैरवःपूर्णरोपोरूपोऽपि स्तरस्य करस्य करस्य परात्मनः मूढास्ते वै न जानन्ति मोहितान् शिवमायया ॐ शं नं गं कं संखम् महाकालभैरवाय नमः महा। नमस्कारमन्त्रः ॐ भैरव्यै ॐ मं महाभैरव्यै ॐ श्रीं सिंहाभैरव्यै ॐ धूम धूम्रभैरव्यै ॐ भीं भीमभैरव्यै ॐ वुं उन्मत्तभैरव्यै ॐ वं वशीकरणभैरव्यै अस्त ओम, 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 भैरव अस्तभरव्यान अशितांगो ुश्चंद क्रोधस्ोन्मस्तैरव कपाली भीषणस्तव संहारस्तभरव अशितांग भैैरव्यान रक्त्वालाजाधरो शशियुतं रत्तां दतेजोमयौ अस्ते शूलकपालपाषडमरुं लोकस्य रक्षाकरं निर्वाणं सुनवाहनं वाहनं त्रिनयन वानन्दकोलाहलम् वन्दे भूतपिशाचनाध वटुकं क्षेत्रस्य पालं शिवम् रुरुभैरवध्यानं निर्वाणं निर्विकल्पं निरूपजमलं निर्विकारं चकारम् ओङ्कारं वज्रदंष्टम् उत वहनयनं रौद्रमुन्मत्तम् भटकारम भक्तनागम गुरुकुटितमुखं भैरवं शूलपाणिं वन्दे कड्गं कपालं दमरुकजितं क्षेत्रपालं नमामि चंड भैरवध्यानं विब्राणं सुब्रवर्णं द्विगुणदजपुलाशभुजं पंचवक्रत्रित्री नेत्रं दानश्चत्रेन्दु हस्तं रजत हिममृतं हिममृतं शङ्कभेषस्य चापं स्थूलं खड्गश्च बाणं दमरुकिकसितां कसि कसिसाख्यमालोच्यमालां सर्वा भीति सर्वा सर्वाभीतिष्ठ दौरभेद सर्वाभीचि सर्वाभीतिष्ठ दौरभेद बुझतागिरि युतं भैरवं सर्वसिद्धिदं क्रोध भैरवं उच्यत भास्कररूप निभस भस्माद्यं वरदं कपालमभयं भदानं करे नीलग्रीवमुदारभूषणशतं चन्तेषु चन्तेषु मूढोज्वलं बन्धूकारुणवासकस्तमभयं देवं सदा भावये उन्मत्तरवध्यानम् एकं कक्वाङ्गहस्तम् पुनरपि भुजगं पाशमेकन्तं कपालं खड्गहस्तं दमरुकसहितं। वामहस्ते पिनाकं यन्द्रात्कं केतुमालां विकृतिसुकृतिनं सर्वयज्ञोपवीतं कालं कालान्तकारं मम मम भयहरं क्षेत्रपालं नमामि कपालभैरवध्यानम्

न संبيه सुला भीमं कटकांगं वामकेशवम रक्तवस्त्रपरिधानं रक्तवाद्यअनुलेपनं नीलग्रीवस्तसंयश्च अर्वाभरणभूषितं यलमेकसमाख्यातम् नील उत्थकेशन् कूत्यकेशन् त्रिकेनत्रकम् ना नागभूषष्टरौद्रश्च हिरूमालाविभूषितं लोपुर स्वर्णपादश्च अत्पा

धनुर्बाणकपालश्चागदाग्निं वरदन्तरदस्तदा वामसव्ये तु पार्श्वे न आयुधानां नीलमेघस्वरूपस्तो स्वरूपन्तो नीलवस्त्रोत्तरीयकं कस्तूर्यादी

धमरुशङ्खं बाणं खड्गं शूलं भयान्वितं धनुर्बाणकपालश्च गदाग्निं वरदं तथा वामसव्येतुपार्श्वेनायुधानां विधन्तदालमेकस्वरूपस्थो नीलवस्तोत्रयीयकं कस्तूर्यादिर्निलेपश्च चेतगन्धाक्षतस्तदा चेदगन्ता गन्ताक्षतन्थदा श्वेतर्कपुष्पमालाश्च त्रिकोणङ्गणसेवितां सर्वालङ्कारसंयुक्तां संहाच्च प्रकीर्तितम् इति भैरवस्तुति कुरुते अष्टभैरवध्यानस्तोत्रं सम्पूर्णम् लोका समस्ता सुखिनो भवन्तु तो, लोका समस्ता सुखिनो भवन्तु तो, लोका समस्ता सुखिनो भवन्तु तो, ओम शान्ते शान्तिः शान्तिः स्वस्ति <maya> <जांगे>